நமஸ்காரம். என் பேர் கீதா ஸ்ரீதரன். மடிப்பாக்கத்தில் இருக்கேன் நான். நான் குழந்தைகளுக்கெல்லாம் வந்து ஸ்லோகங்கள்லாம் சொல்லித் தரலாம், பதம் பிரித்து நல்லா சொல்லித் தரலான்னு ஆசைப்பட்றேன். எல்லா பேரண்ட்ஸும் வந்து குழந்தைகளை ஊக்குவிச்சு கற்றுக்க வைங்கோ, நல்லாயிருக்கும். இப்போ நான் வந்து விஷ்ணு சஹஸ்ரநாமம் பதம் பை பதமாக சொல்லிவிட்டு அப்புறம் வந்து கோரஸாக சொன்னால் நல்லாயிருக்கும். அது இப்போ சொல்கிறேன். பார்ட் 1, பார்ட் 2, பார்ட் 3ன்னு வரும். ஃபுல்லாகவே வந்து முதல்ல தியான ஸ்லோகம், அதுக்கப்புறம் வந்து பலஸ்ருதிலாம் வரும். எல்லாம் ஒன்று ஒன்றா சொல்கிறேன். எல்லாத்தையும் வீடியோவை வந்து ஸ்கிப் பண்ணாமல் ஒரு ஒரு நாளைக்கு ஒன்று ஒன்று குழந்தைகளுக்கு போட்டு நல்லா சொல்லிக் கொடுங்க. அப்புறம் விஷ்ணு சஹஸ்ரநாமம்னா அது ஒரு சான்ஸ்கிரிட் வேதிக் டெக்ஸ்ட்டு. பீஷ்மர் வந்து அம்பு படுக்கையில் இருந்தபோது அவர் வந்து கிருஷ்ணர், அப்புறம் பஞ்சபாண்டவா எல்லாரும் இருக்கா. அப்போ வந்து அவர் சொல்கிறார், இதை மாதிரி 1000 நாமங்களை வந்து நம்ம வந்து டெய்லி சொன்னாலோ இல்லை வந்து முடிஞ்ச போதெல்லாம் கேட்டாலோ நம்ம பண்ணின பாவங்கள் போதும். டெய்லி சொல்கிற போது நம்மளோட மென்டல் வந்து ஸ்ட்ரென்த் ஆகும், நம்மளோட ஸ்ட்ரெஸ் எது இருந்தாலும் ரிலீஃப் ஆகும், நம்ம வேண்டுதல்கள் கோரிக்கைகள் எல்லாமே நிறைவேறும் அப்படின்னு பீஷ்மர் சொல்கிறார். அதை வந்து அங்கே இருந்த வியாசர், அவர் ஒரு சான்ஸ்கிரிட் ஸ்காலர், அவர் தான் இதை வந்து கம்போஸ் பண்ணி நமக்கெல்லாம் விஷ்ணு சஹஸ்ரநாமத்தை ஏற்படுத்தி கொடுத்தவர். அதை எல்லாரும் பயன்படுத்திக்கணும். நமஸ்காரம். இப்போ சொல்லலாமா? சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்ன வதனம் தியாயே சர்வ விக்னோப சாந்தயே. சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயே சர்வ விக்னோபசாந்தயே. யஷ் பரிதவக்த்ராத்யா பாரிஷத்யா பரசதம் விக்னம் நிக்னந்தி சததம் விஸ்வக்சேனம் தமாஸ்ரயே. யஷ்யஸ்பரிதவக்த்ராத்யா பாரிஷத்யா பரசதம் விக்னம் நிக்னந்தி சததம் விஸ்வக்சேனம் தமாஸ்ரயே. வியாசம் வசிஷ்ட நப்தாரம் சக்தே பௌத்ர மகல்மஷம் பராசராத் மஜம் வந்தே சுகதாதம் தபோநிதிம். வியாசம் வசிஷ்ட நப்தாரம் சக்தே பௌத்ரமகல்மஷம் பராசராத்மஜம் வந்தே சுகதாதம் தபோநிதிம். வியாசாய விஷ்ணுரூபாய வியாசரூபாய விஷ்ணவே நமோ வை பிரம்மநிதயே வாசிஷ்டாய நமோ நமः. व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः. अविकाराय सुत्ताय नित्याय परमात्मने सतैकरूप रूपाय विष्णवे सर्वजिष्णवे. अविकाराय सुत्ताय नित्याय परमात्मने सतैकरूपरूपाय विष्णवे सर्वजिष्णवे. यस्य स्मरण मात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे. यस्य स्मरण मात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे. ॐ नमो विष्णवे प्रभविष्णवे. ॐ नमो विष्णवे प्रभविष्णवे. श्रीवैशम्पायन उवाच. श्रीवैशम्पायन उवाच. श्रुत्वा धर्मान् अशेषेण पावनानि च सर्वशः. युधिष्ठिर शान्तनवं पुनरेवाभ्य भाषता. श्रुत्वा धर्मान् अशेषेण पावनानि च सर्वशः. युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत. युधिष्ठिर उवाच. किमेकं दैवतं। லோகே கிம் வியாபேகம் பராயணம் ஸ்துவந்தர்க்கம் கமர்ச்சந்த பிராப்னுயுர் மானவாசுபம் கிமேகம் தெய்வதம் லோகே கிம் வாபேகம் பராயணம் ஸ்துவந்தர்க்கம் கமர்ச்சந்த பிராப்னுயுர் மானவாசுபம் கோ தர்ம சர்வதர்மானாம் பவத பரமோ மதः கிம் ஜபன் முச்சதே ஜந்துர் ஜன்ம சம்சார பந்தனாத் கோ தர்ம சர்வதர்மானாம் பவத பரமோ மதः கிம் ஜபன் முச்சதே ஜந்துர் ஜன்ம சம்சார பந்தனாத். ஸ்ரீ பீஷ்ம உவாச்ச. ஸ்ரீ பீஷ்ம உவாச்ச. ஜகத்பிரபும் தேவதேவம் அனந்தம் புருஷோத்தமம் स्तुवन्नाम सहस्रेण पुरुष सददोतितः. जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुष सददोतितः. तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च. तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च. अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत्. अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्. ब्रह्मण्यं सर्वधर्मज्ञं लोकनां कीर्तिवर्धनं लोकनादं महद्भूतं सर्वभूत भवोद्भवं. ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनादं महद्भूतं सर्वभूतभवोद्भवम्. एष मे सर्वधर्माणां धर्मोति कतमो मतः. यद्भक्त्या पुण्डरीकाक्षं सवै नर्चै नरस्तदा. एष मे सर्वधर्माणां धर्मोति कतमो मतः. यद्भक्त्या पुण्डरीकाक्षं तवै नर्चैर्नरस्तदा. परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं य परायणं. परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं. पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवदं देवदानां च भूतानां यो व्ययपिता. पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवदं देवदानां च भूतानां यो व्ययपिता. यतः सर्वाणि भूतानि भवन्त्याति युगागमे यस्मिं च प्रलयं यान्ति पुनरेव युगक्षये. यतः सर्वाणि भूतानि यादियुगागमे यस्मिं च प्रलयं यान्ति पुनरेव युगक्षये. तस्य लोकप्रधानस्य जगन्नाथस्य भूपदे विष्णोर्नाम सहस्रं मे शृणु पाप भयावहम्. तस्य लोकप्रधानस्य जगन्नाथस्य भूपदे विष्णोर्नाम सहस्रं मे शृणु पापभयावहम्. यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः बर्हिदानि दानि वक्ष्यामि भूतये. यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः बर्हिदानि दानि वक्ष्यामि भूतये. ऋषीर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः. ऋषीर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतां सूद्भवो बीजं शक्तिर्देवकीनन्दनः ऋसामः हृदयं तस्य शान्त्यर्थे विनियुज्यते। अमृतां सूद्भवो बीजं शक्तिर्देवकीनन्दनः ऋसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमं। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णो दिव्य सहस्र नाम सोस्त्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। अस्य श्रीविष्णोर्दिव्यसहस्रनामसहस्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाविष्णु परमात्मा श्रीमन् नारायणो देवता अमृतां सूद्भवो भानुरुदिबीजं। श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां सूद्भवो भानुरुदिबीजं। देवकी नन्दन षष्ठेदि शक्तिः उद्भवः शोभन देव इति परमो मन्त्रः। देवकी नन्दन षष्ठेदि शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः। सङ्गभृन्नन्दहि चक्रीति कीलकं सार्ङ्गधन्वा गदाधर इत्यश्रं रदाङ्गबाणि रक्षोभ्य इति नेत्रम्। देव इति परमो मन्त्र। सङ्गभृन्नन्दगी चक्रीति कीलकं सार्गधन्वा गदाधर इत्यश्रं रदाङ्गबाणि रक्षोभ्य इति नेत्रम्। त्रिसामा सामग सामेति कवचम् आनन्दं परब्रह्मेति योनिः। ऋतुसुदर्शन काल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानं। श्रीमहाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः। ऋतुसुदर्शन काल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानं। श्रीमहाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलस सैकते मौक्तिकानां मालाक्लुप्ता सनस्त स्फटिक मणिनिभैर्मौक्तिकैर्मण्डिताङ्गः। क्षीरोदन्वत्प्रते च शुचिमणिविलस सैकते मौक्तिकानां मालाक्लुप्ता सनस्त स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः। शुभ्रै रभ्रै रथप्रै रुपरि विरचितैर्मुक्तपीयूष वरुषैः। शुभ्रैरभ्रैरदप्रै रुपरि विरचितैर्मुक्तपीयूषवर्षैः। आनन्देन पुनीयाद् हरिनलिनकथा शङ्खपाणिर्मुकुन्दः। आनन्देन पुनीयादिर्हरिनलिनकथा शङ्खपाणिर्मुकुन्दः। भूपादौ यस्य नाभिर्वियदसुरनिल चन्द्रसूर्यौ च नेत्रे। भूपादौ यस्य नाभिर्वेदसुरनिल चन्द्रसूर्यौ च नेत्रे। कर्णावासा सुरोध्यौर्मुखमभिदहनो यस्य वास्तेयमद्भिः। कर्णावासा शिरोद्योर्मुखमभिदहनो यस्य वास्तेयमब्धिः। अन्तस्थं यस्य विश्वं सुरनरकखगो भोगिगन्धर्वदैत्यैः। अन्तस्थं यस्य विश्वं सुरनरकखगो भोगिगन्धर्वदैत्यैः। चित्रं रं रम्यते तं त्रिभुवनभविषं। विष्णुमीशं नमामि। चित्रं रम्यते तं त्रिभुवनवभुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्तागारं भुजगशयनं पद्मनाभं सुरेशं विश्वागारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद् ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। शान्तागारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं। पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्त भूतानाम् आदिभूताय भूभृदे अनेकरूपरूपाय विष्णवे प्रभविष्णवे। नमस्तमस्तभूतानाम् आदिभूताय भूभृदे अनेकरूपरूपाय विष्णवे प्रभविष्णवे। चचङ्गचक्रं सकरीडकुण्डलं सबीदवत्सं सरसीरुगेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा सदुर्भुजं। चचङ्गचक्रं सकरीडकुण्डलं सबीदवत्सं सरसीरुगेक्षणं सहारवक्षस्थलशोभुकौस्तुभं नमामि विष्णुं शिरसा सदुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अम्बुदश्यामम् आयदाक्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मणी सत्यभामाभ्यां सगिदं कृष्णमाश्रये। छायां पारिजातस्य छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अम्बुदश्यामम् आयदाक्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मणी सत्यभामाभ्यां सगिदं कृष्णमाश्रये। हरि ओम्। ॐ नमो भगवते வாசுதேவாய. பார்ட் 1 முடிஞ்சுடுத்து. அடுத்தது பார்ட் 2 வந்து 1000 நாமாவளி விஷ்ணுவோட நாமம், அது ரெண்டாவது பார்ட்டில் பார்ப்போம். சோஸ்திரமாலான்ற யூடியூப் சேனல் க்ரியேட் பண்ணியிருக்கேன். எல்லாருக்கும் இது பயனுள்ளதாக இருக்கும், பெனிஃபிட் ஆகணும். பிடிச்சிருந்தா லைக் பண்ணுங்கள், ஷேர் பண்ணுங்கள், சப்ஸ்கிரைப் பண்ணுங்கள்.